प्रगायत्रेण गायत पवमानं विचरिषणिं इन्दुं सहस्रचक्षसं तन्द्वा सहस्रचक्षसमथो सहस्रभर्णसम् अतिवारान् पवमानो असिष्यदल् कलश अभिधावति इन्द्रस्य हार्द्याविशन् इन्द्रस्य सोमराधशेषं पवस्वविचर्षणेः प्रजावद्रेत आभरः अयावीति परिस्रवयस्त इन्दो मदेष्वा अवाहन्नवतीर्नवा पुरःसद्य इत्थाधिये दिवो दासाय शम्बरम् अधत्यन्तुर्वशंयदुं परिणो अश्वमश्ववित् गोमदिन्दो हिरण्यवल् क्षरासहस्रिणीरिषा पवमानस्य ते वयं पवित्रमभ्युन्दताः सखि त्वमावृणीमहे ये ते पवित्रमूर्मयोभिक्षरन्ति धारयाः तेभिर्नः सोममृळयाः सनः पुनान आभररयिं वीरवतीमिषम् ईशानः सोमविश्वता एतमुत्यन्दशक्षिपो मृजन्ति सिन्धुमातरम् समादित्येभिरक्षताः समिन्द्रेणोत वायुना सुत एति पवित्र आह संसूयस्य रश्मिभिः स नो भगाय वायवे पूष्णे पवस्वमधुमहान् चारुर्मित्रे वरुणे चाह उच्चाते जातमन्धसो दिविषद्भूम्याददेः उग्रं शर्म महिश्रवा एनाविश्वान्यर्य आहात् युम्नानि मानुषाणां शिशासन्तो वनामहेः स न इन्द्राय यज्ञवे वरुणाय मरुद्भ्या वरिवो विपरिस्रवाः उपोषु जातमप्तुरङ्गोभिर्भङ्गं परिष्कृतम् इन्दुं देवाः अयासिषु तमिद्वर्धन्तु नो गिरो वत्सं संशिश्वरीरिवाः य इन्द्रस्य हृदं सनी अरिषाणः सोमशङ्गवे धुक्षस्वपिप्युषीमिषं वर्धासमुद्रमुख्यम् पवमानोः अजीजनदिवश्चित्रं न तन्यतुं ज्योतिर्पैश्वानरं बृहल् पवमानस्य ते रसो मदो राजन्नदुच्छुनाः विवारमप्यमरिषतीः पवमानरसस्तव दक्षो विराजति द्युमान् ज्योतिर्विश्वं स्वर्दृशेः यस्ते मदो वरेण्यस्तेनापवस्वान्धसः देवा वीरघशंसः यघ्निर्वृत्रममित्रियं सस्निर्
भाजन दिवे दिवे हे गोषा उ अश्वसा असी सम्मिश्लो अरुषो भवसूपस्थाभिर्न धेनुभिः सीदञ्छ्येनो नयो निमाः सपवस्वय आविथेन्द्रं वृत्राय हन्तवेहे वब्रिवां सम्महीरपाः सुवीरासो वयं धनाजयेम सोममीढ्वाः पुनानो वर्धनो गिरा त्वोतासस्तवावसास्यामवन्वन्द आमुरा सोमव्रतेषु जागृही अपघ्नन् पवते मृधोपसोमो अराप्णाः गच्छन्निन्द्रस्य निष्कृतम् महो नो राय आभरपवमानजहि मृधा राहस्वेन्दो वीरवद्यशा नत्वा शतं च न हृतो राधो दित्थसन्दमामिनन् यत्पुनानो मखस्य से पवस्वेन्दो वृषासुतः कृधीनो यशसो जने विश्वा अपद्विषो जिहि अस्य ते सख्ये वयं तवेन्दोद्युम्न उत्तमेः सा सह्यामपृतन्यता याते भीमान्यायुधा तिग्मानि सन्ति धूर्बणे रक्षासमस्य नो निदा